ॐ पार्थाय प्रतिभोगिता भगवता नारायणेन स्वयं व्यासेन ग्रथिता पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवते अष्टादशाध्यायिनीम् अम्ब त्वानुसन्ततामि भगवद्गीते भवद्वेषिणी नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय च पुत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतमुखे नमः। सर्वोपनिषदो गावः दोक्ता गोपानन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवस्तं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणजटाकयत्र जटला गान्धारनीलोत्पला शल्यग्राहदीर्घेण मदनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरविकर्णो दुर्योधनीं वर्धिनी श्रोत्तिर्खलु पाण्डवैरनैकैवर्तककेशवः पाराशल्यमजः सर्वजमलम् गीतार्थघण्टोद्घटम् नानाख्याप्रकेशरम् हरिकथा सम्बोधनबोधितम् लोके षड्जनषट्पहैहरः पेवीयमाणम् बुधा भारतपङ्कजम् कलिमलप्रध्वंसिनः श्रेयसे मूकम् करोति वाचालम् पङ्गुम् लङ्घयते गिरिम् यत्कृपातमहते परमानन्दमादम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैश्चाग्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः।